प्रथमं तु हरिं विद्यत्, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं च, चतुर्थं वामनं तथा, पञ्चमं वेदगर्भां च, षष्ठमं मधुसूदनं, सप्तमं वासुदेवं च, वराहं च अष्टमं तथा, नवमं पुण्डरीकाक्षं, दशमं तु जनार्दनं, कृष्णम् एकादशं प्रोक्तं, द्वादशं श्रीधरं तथा। एतद्वादशनामानि मया प्रोक्तानि फल्गुण, कालत्रयं पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य, कन्यादानशतस्य च, अश्वमेधसहस्रस्य फलमाप्नोति मानवः।